षट्त्रिंशः सर्गः। भूय एव महातेजा हनुमान् मारुतात्मजः अब्रवीत् प्रश्रितं वाक्यं सीताप्रत्ययकारणात्। वानरोऽहं महाभागे दूतो रामस्य धीमतः रामनामाङ्कितं चेदं पश्य देव्यङ्गुलीयकम्। प्रत्ययार्थं तवानीतं तेन दत्तं महात्मना समाश्वसि हि भद्रन्ते क्षीणदुःखफलाह्यसि। गृहीत्वा प्रेक्षमाणा सा भर्तुः करविभूषणम् भर्तारमिव सम्प्राप्ता जानकी मुदिताभवत्। चारु तद्वदनन्तस्यास्ताम्रशुक्लायते क्षणम् अशोभत विशालाक्ष्या राहुमुक्त इवोडुराट्। ततः सा ह्रीमती बाला भर्तृसन्देशहर्षिता परितुष्टा प्रियं कृत्वा प्रशशंस महाकपिं। विक्रान्तस्त्वं समर्थस्त्वं प्राज्ञस्त्वं वानरोत्तम येनेदं राक्षसपदं त्वयैकेन प्रदर्शितं। शतयोजनविस्तीर्णः सागरो मकरालयः विक्रमश्लाघनीयेन क्रमता गोष्पदीकृतः। न हि त्वां प्राकृतं मन्ये वानरं वानरर्षभ यस्य ते नास्ति सन्त्रासो रावणान्नापि सम्भ्रमः। अर्हसे च कपिश्रेष्ठ मया समभिभाषितुं यद्यसि प्रेषितस्तेन रामेण विदितात्मना। प्रेषयिष्यति दुर्धर्षो रामो न ह्यपरीक्षितं पराक्रममविज्ञाय मत्सकाशं विशेषतः। दिष्ट्या सकुशली रामो धर्मात्मा सत्यसङ्गरः लक्ष्मणश्च महातेजाः सुमित्रानन्दवर्धनः। कुशली यदि काकुत्स्थः किन्नु सागरमेखलां महीं दहति कोपेन युगान्ताग्निरिवोत्थितः। अथवा शक्तिमन्तौ तौ सुराणामपि निग्रहे ममैव तु न दुःखानामस्ति मन्ये विपर्ययः। कच्चिन्न व्यथितो रामः कच्चिन्न परितप्यते उत्तराणि च कार्याणि कुरुते पुरुषोत्तमः। कच्चिन्न दीनसम्भ्रान्तः कार्येषु च न मुह्यते कच्चित् पुरुषकार्याणि कुरुते नृपतेः सुतः। द्विविधं त्रिविधोपायमुपायमपि सेवते विजिगीषु सुहृत्कच्चिन्मित्रेषु च परन्तपः। कच्चिन्मित्राणि लभते मित्रैश्चाप्यभिगम्यते कच्चित् कल्याणमित्रश्च मित्रैश्चापि पुरस्कृतः। कच्चिदाशास्ति देवानां प्रसादं पार्थिवात्मजः कच्चित् पुरुषकारञ्च दैवञ्च प्रतिपद्यते। कच्चिन्न विगतस्नेहः विवासान्मयि राघवः कच्चिन्मां व्यसनादस्मान्मोक्षयिष्यति वानर। सुखानामुचितो नित्यमसुखानामनूचितः दुःखमुत्तरमासाद्य कच्चिद्रामो न सीदति। कौसल्यायास्तथा कच्चित् सुमित्रायास्तथैव च
अभीक्ष्णं श्रूयते कच्चित् कुशलं भरतस्य च मन्निमित्तेन मानार्हः कच्चिच्छोकेन राघवः कच्चिन्नान्यमनारामः कच्चिन्मां तारयिष्यति कच्चिदक्षौहिणीं भीमां भरतो भ्रातृवत्सलः ध्वजिनीं मन्त्रिभिर्गुप्तां प्रेषयिष्यति मत्कृते वानराधिपतिः श्रीमान् सुग्रीवः कच्चिदेष्यति मत्कृते हरिभिर्वीरैर्वृतो दन्तनखायुधैः कच्चिच्च लक्ष्मणः शूरः सुमित्रानन्दवर्धनः अस्त्रविच्छरजालेन राक्षसान् विधमिष्यति रौद्रेण कच्चिदस्त्रेण ज्वलतानिह तन्रणे द्रक्ष्यां यल्पेण कालेन रावणं ससुहृज्जनं कच्चिन्न तद्धेमसमानवर्णं तस्याननं पद्मसमानगन्धे मया विना शुष्यति शोकदीनं जलक्षये पद्ममिवातपेन धर्मापदेशात्यजतश्च राज्यं माञ्चाप्यरण्यन्नयतः पदातिं नासीद्व्यथा यस्य न भीर्न शोकः कच्चित् सधैर्यं हृदये करोति न चास्य माता न पिता च नान्यः स्नेहाद्विशिष्टोऽस्ति मया समो वा तावत्त्वहं दूतजिजीविषेयं यावत् प्रवृत्तिं शृणुयां प्रियस्य इतीव देवी वचनं महार्थं तं वानरेन्द्रं मधुरार्थमुक्त्वा श्रोतुं पुनस्तस्य वचोभिरामं रामार्थयुक्तं विरराम रामा सीताया वचनं श्रुत्वा मारुतिर्भीमविक्रमः शिरस्यञ्जलिमाधाय वाक्यमुत्तरमब्रवीत् न त्वामिहस्थां जानीते रामः कमललोचने तेन त्वान्नानयत्याशु शचीमिव पुरन्दरः श्रुत्वैव तु वचो मह्यं क्षिप्रमेष्यति राघवः चमूं प्रकर्षन् महतीं हरिऋक्षगणसङ्कुलाम् विष्टम्भयित्वा बाणौघैरक्षोभ्यं वरुणालयं करिष्यति पुरीं लङ्कां काकुत्स्थः शान्तराक्षसाम् तत्र यद्यन्तरां मृत्युर्यदि देवाः सहासुराः स्थास्यन्ति पथि रामस्य सतानपि वधिष्यति तवादर्शनजेनार्ये शोकेन सपरिप्लुतः न शर्म लभते रामः सिंहार्दित इव द्विपः मलयेन च विन्ध्येन मेरुणा मन्दरेण च दुर्धरेण च ते देवी शपे मूलफलेन च यथा सुनयनं वल्गो बिम्बोष्ठं चारुकुण्डलं मुखं द्रक्ष्यसि रामस्य पूर्णचन्द्रमिवोदितं क्षिप्रं द्रक्ष्यसि वैदेही रामं प्रस्रवणी गिरौ शतक्रतुमिवासीनं नागराजस्य मूर्धनि न मांसन् राघवो भुङ्क्ते न चापि मधुसेवते वन्यं सुविहितं नित्यं भक्तमश्नाति पञ्चमम् नैव दंशान्न मशकान्न कीटान्न सरीसृपान् राघवोपनयेद्गात्रात्त्वद्गतेनान्तरात्मना नित्यं ध्यानपरो रामो
नित्यं शोकपरायणः नान्यच्चिन्तयते किञ्चित् स तु कामवशं गतः अनिद्रः सततं रामः सुप्तोऽपि च नरोत्तमः सीतेति मधुरां वाणीं व्याहरन् प्रतिबुध्यते दृष्ट्वा फलं वा पुष्पं वा यद्वान्यत्सु मनोहरं बहुशोहा प्रियेत्येवं श्वसंस्त्वामभिभाषते स देवि नित्यं परितप्यमानस्त्वामेव सीतेत्यभिभाषमाणः धृतव्रतो राजसुतो महात्मा तवैव लाभाय कृतप्रयत्नः सा रामसङ्कीर्तनवीतशोका रामस्य शोकेन समानशोका शरन्मुखे साम्बुदशेषचन्द्रा निषेव वैदेहसुता बभूव इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 36 सर्गः 37 सर्गः सीता तद्वचनं श्रुत्वा पूर्णचन्द्रनिभानना हनुमन्तमुवाचेदं धर्मार्थसहितं वचः अमृतं विषसंसृष्टं त्वया वानरभाषितं यच्च नान्यमनारामो यच्च शोकपरायणः ऐश्वर्ये वा सुविस्तीर्णे व्यसने वा सुदारुणे रज्ज्वेव पुरुषं बद्ध्वा कृतान्तः परिकर्षति विधिर्नूनमसंहार्यः प्राणिनां प्लवगोत्तम सौमित्रिं मां च रामं च व्यसनैः पश्य मोहितान् शोकस्यास्य कदा पारं राघवोऽधिगमिष्यति प्लवमानः परिश्रान्तो हतनौ सागरे यथा राक्षसानां वधं कृत्वा सूदयित्वा च रावणं लङ्कामुन्मूलितां कृत्वा कदा द्रक्ष्यति मां पतिः स वाच्यः सन्त्वरस्वेति यावदेव न पूर्यते अयं संवत्सरः कालस्तावद्धि मम जीवितम् वर्तते दशमो मासो द्वौ तु शेषौ प्लवङ्गम रावणेन नृशंसेन समयो यः कृतो मम विभीषणेन च भ्रात्रा मम निर्यातनं प्रति अनुनीतः प्रयत्नेन न च तत्कुरुते मतिं मम प्रतिप्रदानं हि रावणस्य न रोचते रावणं मार्गते संख्ये मृत्युः कालवशं गतं ज्येष्ठा कन्या नला नाम विभीषणसुता कपे तया ममेदमाख्यातं मात्रा प्रहितया स्वयम् असंशयं हरिश्रेष्ठ क्षिप्रं मां प्राप्स्यते पतिः अन्तरात्मा हि मे शुद्धस्तस्मिंश्च बहवो गुणाः उत्साहः पौरुषं सत्त्वमानृशंस्यं कृतज्ञता विक्रमश्च प्रभावश्च सन्ति वानरराघवे 14 सहस्राणि राक्षसानां जघानयः जनस्थाने विना भ्रात्रा शत्रुः कस्तस्य नु द्विजेत् न स शक्यस्तुलयितुं व्यसनैः पुरुषर्षभ अहं तस्य प्रभावज्ञा शक्रस्येव पुलोमजा शरजालांशुमान् शूरः
कपे रामदिवाकरः शत्रुरक्षोमयन्तोऽयमुपशोषन्नयिष्यति इति सञ्जल्पमानान्तां रामार्थे शोककर्षिताम् अश्रुसम्पूर्णनयनामुवाच वचनं कपिः श्रुत्वैव तु वचो मह्यं क्षिप्रमेष्यति राघवः चमूं प्रकर्षन् महतीं हर्यृक्षगणसङ्कुलाम् अथवा मोचयिष्यामि त्वामद्यैव वरानने अस्माद्दुःखादुपारोह मम पृष्ठमनिन्दिते त्वां हि पृष्ठगतां कृत्वा सन्तरिष्यामि सागरं शक्तिरस्ति हि मे वोढुं लङ्कामपि स रावणाम् अहं प्रस्रवणस्थाय राघवायाद्य मैथिली प्रापयिष्यामि शक्राय हव्यं हुतमिवानलः द्रक्ष्यस्यद्वैव वैदेही राघवं सह लक्ष्मणं व्यवसायसमायुक्तं विष्णुं दैत्यवधे यथा त्वद्दर्शनकृतोत्साहमाश्रमस्थं महाबलं पुरन्दरमिवासीनं नागराजस्य मूर्धनि पृष्ठमारोह मे देवी मा विकाङ्क्षस्व शोभने योगमन्विच्छ रामेण शशाङ्केनेव रोहिणी कथयन्तीव चन्द्रेण सूर्येण च महार्चिषा मत्पृष्ठमधिरुह्य त्वं ताराकाशमहार्णवम् न हि मे सम्प्रयातस्य त्वामितो नयतोऽङ्गने अनुगन्तुं गतिं शक्ताः सर्वे लङ्कानिवासिनः यथैवाहमिह प्राप्तस्तथैवाहमसंशयम् यास्यामि पश्य वैदेही त्वामुद्यम्य विहायसम् मैथिली तु हरिश्रेष्ठा श्रुत्वा वचनमद्भुतं हर्षविस्मितसर्वाङ्गी हनुमन्तमथाब्रवीत् हनुमन्दूरमध्वानं कथं मां वोढुमिच्छसि तदेव खलु ते मन्ये कपित्वं हरियूथप कथं वाल्पशरीरस्त्वं मामितो नेतुमिच्छसि सकाशं मानवेन्द्रस्य भर्तुर्मे प्लवगर्षभ सीताया वचनं श्रुत्वा हनुमान् मारुतात्मजः चिन्तयामास लक्ष्मीवान्नवं परिभवं कृतम् न मे जानाति सत्वं वा प्रभावं वासि ते क्षणा तस्मात् पश्यतु वैदेही यद्रूपं मम कामतः इति सञ्चिन्त्य हनुमांस्तदा प्लवगसत्तमः दर्शयामास वैदेह्याः स्वन्द्रूपमरिमर्दनः स तस्मात् पादपाद्धीमानाप्लुत्य प्लवगर्षभः ततो वर्धितुमारेभे सीताप्रत्ययकारणात् मेरुमन्दरसङ्काशो बभौ दीप्तानलप्रभः अग्रतो व्यवतस्थे च सीताया वानरोत्तमः हरिः पर्वतसङ्काशस्ताम्रवक्त्रो महाबलः वज्रदंष्ट्रनखो भीमो वैदेहीमिदमब्रवीत् सपर्वतवनोद्देशां साट्टप्राकारतोरणां लङ्कामिमां सनाथां वा नयितुं शक्तिरस्ति मे तदवस्थाप्यतां बुद्धिरलं देवि विकाङ्क्षया
विशोकं कुरु वैदेही राघवं सह लक्ष्मणं तं दृष्ट्वा चलसङ्काशमुवाच जनकात्मजा पद्मपत्रविशालाक्षी मारुतस्यौरसंसुतं तव सत्त्वं बलं चैव विजानामि महाकपे वायोरिव गतिं चैव तेजश्चाग्निरिवाद्भुतम् प्राकृतोऽन्यः कथञ्चेमां भूमिमागन्तुमर्हति उदधेरप्रमेयस्य पारं वानरपुङ्गव जानामि गमने शक्तिं नयने चापि ते मम अवश्यं सम्प्रधार्याशु कार्यसिद्धिर्महात्मनः अयुक्तं तु कपिश्रेष्ठ मम गन्तुं त्वया नघ वायुवेगसवेगस्य वेगो मां मोहयेत्तव अहमाकाशमापन्ना ह्युपर्युपरि सागरं प्रापतेयं हि ते पृष्ठाद्भयाद्वेगेन गच्छतः पतिता सागरे चाहं तिमिनक्रझषाकुले भवेयमाशु विवशा यादसामन्नमुत्तमम् न च शक्ष्ये त्वया सार्धं गन्तुं शत्रुविनाशन कलत्रवति सन्देहस्त्वय्यपि स्यादसंशयः ह्रियमाणान् तु मां दृष्ट्वा राक्षसा भीमविक्रमाः अनुगच्छेयुरादिष्टा रावणेन दुरात्मना तैस्त्वं परिवृतः शूरैः शूलमुद्गरपाणिभिः भवेस्त्वं संशयं प्राप्तो मया वीरकलत्रवान् सायुधा बहवो व्योम्नि राक्षसास्त्वं निरायुधः कथं शक्ष्यसि संयातुं मां चैव परिरक्षितुं युध्यमानस्य रक्षोभिस्तव तैः क्रूरकर्मभिः प्रपतेयं हि ते पृष्ठाद्भयार्ता कपिसत्तमा अथ रक्षांसि भीमानि महान्ति बलवन्ति च कथञ्चित् साम्पराये त्वां जयेयुः कपिसत्तमा अथवा युध्यमानस्य पतेयं विमुखस्य ते पतिताञ्च गृहीत्वा मां नयेयुः पापराक्षसाः मां वा हरेयुस्त्वद्धस्ताद्विषसेयुरथापि वा अव्यवस्थौ हि दृश्येते युद्धे जयपराजयौ अहं वापि विपद्येयं रक्षोभिरभितर्जिता त्वत्प्रयत्नो हरिश्रेष्ठ भवेन्निष्फल एव तु कामं त्वमसि पर्याप्तो निहन्तुं सर्वराक्षसान् राघवस्य यशो हि ये त्वया शस्तैस्तु राक्षसैः अथवादाय रक्षांसि न्यसेयुः संवृते हि माम् यत्र ते नाभिजानीयुर्हरयो नापि राघवौ आरम्भस्तु मदर्थोऽयं ततस्तव निरर्थकः त्वया हि सह रामस्य महानागमने गुणः मयि जीवितमायत्तं राघवस्य महात्मनः भ्रातॄणां च महाबाहो तव राजकुलस्य च तौ निराशौ मदर्थं तु शोकसन्तापकर्षितौ सह सर्वर्क्षहरिभिस्त्यक्ष्यतः प्राणसङ्ग्रहम् भर्तृभक्तिं पुरस्कृत्य रामादन्यस्य वानर
न स्पृशामि शरीरं तु पुंसो वानरपुङ्गव यदहङ्गात्रसंस्पर्शं रावणस्य बलाद्गता अनीशा किं करिष्यामि विनाथा विवशा सती यदि रामो दशग्रीवमिह हत्वा सबान्धवं मामितो गृह्य गच्छेत तत्तस्य सदृशं भवेत् श्रुता हि दृष्टाश्च मया पराक्रमा महात्मनस्तस्य रणावमर्दिनः न देवगन्धर्वभुजङ्गराक्षसा भवन्ति रामेण समाहि संयुगे समीक्ष्य तन्संयतिचित्रकार्मुकं महाबलं वासवतुल्यविक्रमं सलक्ष्मणं को विषहेतराघवं हुताशनन्दीप्तमिवानिलेरितं सलक्ष्मणं राघवमाजिमर्दनं दिशागजं मत्तमिव व्यवस्थितं सहेतको वानरमुख्यसंयुगे युगान्तसूर्यप्रतिमं शरार्चिषम् समे हरिश्रेष्ठसलक्ष्मणं पतिं सयूथपङ्क्षिप्रमिहोपपादय चिराय रामं प्रतिशोककर्षितां कुरुष्व मां वानरमुख्यहर्षिताम् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 37 सर्गः 38 सर्गः ततः स कपिशार्दूलस्तेन वाक्येन हर्षितः सीतामुवाच तच्छ्रुत्वा वाक्यं वाक्यविशारदः युक्तरूपं त्वया देवी भाषितं शुभदर्शने सदृशं स्त्रीस्वभावस्य साध्वीनां विनयस्य च स्त्रीत्वं न तु समर्थं हि सागरं व्यतिवर्तितुं मामधिष्ठाय विस्तीर्णं शतयोजनमायतं द्वितीयं कारणं यच्च ब्रवीषि विनयान्विते रामादन्यस्य नार्हामि संस्पर्शमिति जानकी एतत्ते देवि सदृशं पत्न्यास्तस्य महात्मनः काह्यन्या त्वामृते देवी ब्रूयाद्वचनमीदृशम् श्रोष्यते चैव काकुत्स्थः सर्वं निरवशेषतः चेष्टितं यत्त्वया देवी भाषितं मम चाग्रतः कारणैर्बहुभिर्देवी रामप्रियचिकीर्षया स्नेहप्रस्कन्नमनसा मयैतत्समुदीरितम् लङ्काया दुष्प्रवेशत्वाद्दुस्तरत्वान्महोदधेः सामर्थ्यादात्मनश्चैव मयैतत्समुदीरितम् इच्छामि त्वां समानेतुमद्यैव रघुबन्धुना गुरुस्नेहेन भक्त्या च नान्यथैतदुदाहृतम् यदि नोत्सहसे यातुं मया सार्थमनिन्दिते अभिज्ञानं प्रयच्छत्वं जानीयाद्राघवो हि यत् एवमुक्ता हनुमता सीता सुरसुतोपमा उवाच वचनं मन्दं बाष्पप्रग्रथिताक्षरम् इदं श्रेष्ठमभिज्ञानं ब्रूयास्त्वं तु मम प्रियम् शैलस्य चित्रकूटस्य पादे पूर्वोत्तरे पुरा तापसाश्रमवासिन्याः
प्राज्यमूलफलोदके तस्मिन् सिद्धाश्रमे देशे मन्दाकिन्या विदूरतः तस्योपवनषण्डेषु नानापुष्पसुगन्धिषु विहृत्य सलिलक्लिन्ना ममाङ्के समुपाविशः। ततो मांससमायुक्तो वायसः पर्यतुण्डयत् तमहं लोष्टमुद्यम्य वारयामि स्म वायसम्। दारयन् स च मां काकस्तत्रैव परिलीयते न चाप्युपारमन्मांसाद्भक्षार्थी बलिभोजनः। उत्कर्षन्त्याञ्च रशनां क्रुद्धायां मयि पक्षिणी स्रस्यमाने च वसने ततो दृष्टा त्वया ह्यहम्। त्वयापहसिता चाहं क्रुद्धा संलज्जिता तदा भक्षगृध्नेन काकेन दारिता त्वामुपागता। आसीनस्य च ते श्रान्ता पुनरुत्सङ्गमाविशम् क्रुध्यन्ती च प्रहृष्टेन त्वयाहं परिसान्त्विता। बाष्पपूर्णमुखी मन्दं चक्षुषी परिमार्जति लक्षिताहं त्वया नाथ वायसेन प्रकोपिता। परिश्रमात् प्रसुप्ता च राघवाङ्केऽप्यहं चिरं पर्यायेण प्रसुप्तश्च ममाङ्के भरताग्रजः। स तत्र पुनरेवाथ वायसः समुपागमत् ततः सुप्तप्रबुद्धां मां रामस्याङ्कात् समुत्थितां वायसः सहसागम्य विददारस्तनान्तरे पुनः पुनरथोत्पत्य विददारसमां भृशम्। ततः समुक्षितो रामो मुक्तैः शोणितबिन्दुभिः वायसेन ततस्तेन बलवत्क्लिश्यमानया समयाबोधितः श्रीमान् सुखसुप्तः परन्तपः। समान् दृष्ट्वा महाबाहुर्वितुन्नांस्तनयोस्तदा आशीविष इव क्रुद्धश्वसन् वाक्यमभाषत। केन तेनागनासोरो विक्षतं वै स्तनान्तरं कः क्रीडति सरोषेण पञ्चवक्त्रेण भोगिना। वीक्षमाणस्ततस्तं वै वायसं समुदैक्षत नखैः सरुधिरैस्तीक्ष्णैर्मामेवाभिमुखं स्थितम्। पुत्रः किल स शक्रस्य वायसः पततां वरः धरान्तरगतः शीघ्रं पवनस्य गतौ समः। ततस्तस्मिन्महाबाहुः कोपसंवर्तिते क्षणः वायसे कृतवान् क्रूरां मतिं मतिमतां वरः। सदर्भं संस्तराद्गृह्य ब्राह्मेणास्त्रेण योजयत् सदीप्त इव कालाग्निर्जज्ज्वालाभिमुखो द्विजम्। सतं प्रदीप्तं चिक्षेप दर्भन्तं वायसं प्रति ततस्तं वायसन्दर्भः सोऽम्बरेणुजगामः। अनुसृष्टस्तदा काको जगाम विविधां गतिं त्राणकाम इमं लोकं सर्वं वै विचचारः। स पित्रा च परित्यक्तः सुरैश्च समहर्षिभिः त्रीन् लोकान् सम्परिक्रम्य तमेव शरणं गतः। स तन्निपतितं भूमौ
शरण्यः शरणागतं वधार्हमपि काकुत्स्थः कृपया पर्यपालयत्। परिद्यूनं विषण्णं च सतमायान्तमब्रवीत्। मोघं कर्तुं न शक्यन्तो ब्राह्ममस्त्रं तदुच्यताम्। हिनस्तु दक्षिणाक्षित्वच्छर इत्यथसोऽब्रवीत्। ततस्तस्याक्षिकाकस्य हिनस्ति स्म स दक्षिणं दत्त्वा स दक्षिणं नेत्रं प्राणेभ्यः परिरक्षितः। स रामाय नमस्कृत्य राज्ञे दशरथाय च विसृष्टस्तेन वीरेण प्रतिपेदे स्वमालयम्। मत्कृते काकमात्रे तु ब्रह्मास्त्रं समुदीरितं कस्माद्यो मां हरेत्वत्तः क्षमसे तं महीपते। स कुरुष्व महोत्साहः कृपां मयि नरर्षभ। त्वया नाथवती नाथ ह्यनाथा इव दृश्यते। आनृशंस्यं परो धर्मस्त्वत्त एव मया श्रुतः। जानामि त्वां महावीर्यं महोत्साहं महाबलम्। अपारपारमक्षोभ्यं गाम्भीर्यात् सागरोपमं। भर्तारं स समुद्राय धरण्या वासवोपमम्। एवमस्त्रविदान् श्रेष्ठः सत्यवान् बलवानपि किमर्थमस्त्रं रक्षस्सु न योजयसि राघव। न नागा नापि गन्धर्वा नासुरा न मरुद्गणाः रामस्य समरे वेगं शक्ताः प्रतिसमाधितुम्। तस्य वीर्यवतः कश्चिद्यद्यस्ति मयि सम्भ्रमः किमर्थं न शरैस्तीक्ष्णैः क्षयं नयति राक्षसान्। भ्रातुरादेशमादाय लक्ष्मणो वा परन्तपः कस्य हेतोर्न मां वीरः परित्राति महाबलः। यदि तौ पुरुषव्याघ्रौ वाय्वग्निसमतेजसौ सुराणामपि दुर्धर्षौ किमर्थं मामुपेक्षतः। ममैव दुष्कृतं किञ्चिन्महदस्ति न संशयः। समर्थावपि तौ यन्मां नावेक्षेते परन्तपौ। वैदेह्या वचनं श्रुत्वा करुणं साश्रुभाषितम् अथाब्रवीन्महातेजा हनुमान् मारुतात्मजः। त्वच्छोकविमुखो रामो देवि सत्येन मे शपे। रामे दुःखाभिपन्ने च लक्ष्मणः परितप्यते। कथञ्चिद्भवती दृष्टा न कालः परिशोचितुम्। इमं मुहूर्तं दुःखानां द्रक्ष्यस्यन्तमनिन्दिते। तावुभौ पुरुषव्याघ्रौ राजपुत्रौ महाबलौ त्वद्दर्शनकृतोत्साहौ लङ्कां भस्मीकरिष्यतः। हत्वा च समरे क्रूरं रावणं सह बान्धवं। राघवस्त्वां विशालाक्षी नेष्यति स्वां पुरीं प्रति। ब्रूहि यद्राघवो वाच्यो लक्ष्मणश्च महाबलः। सुग्रीवो वापि तेजस्वी हरयोऽपि समागताः। इत्युक्तवती तस्मिंस्तु सीता सुरसुतोपमा। उवाच शोकसन्तप्ता हनुमन्तं प्लवङ्गमम्।
कौसल्यालोकभर्तारं सुषुवेयं मनस्विनी तं ममार्थे सुखं पृच्छ शिरसा चाभिवादय। स्रजश्च सर्वरत्नानि प्रियायाश्च वराङ्गनाः ऐश्वर्यञ्च विशालायां पृथिव्यामपि दुर्लभं पितरं मातरं चैव सम्मान्याभिप्रसाद्य च अनुप्रव्रजितो रामं सुमित्रायेन सुप्रजाः। आनुकूल्येन धर्मात्मा त्यक्त्वा सुखमनुत्तमम् अनुगच्छति काकुत्स्थं भ्रातरं पालयन् वने। सिंहस्कन्धो महाबाहुर्मनस्वी प्रियदर्शनः पितृवद्वर्तते रामे मातृवन्मान् समाचरन्। ह्रियमाणान् तदा वीरो न तु मां वेद लक्ष्मणः वृद्धोपसेवी लक्ष्मीवान् शक्तो न बहुभाषिता राजपुत्रः प्रियश्रेष्ठः सदृशश्वशुरस्य मे। मत्तः प्रियतरो नित्यं भ्राता रामस्य लक्ष्मणः नियुक्तो धुरि यस्यान्तो तामुद्वहति वीर्यवान्। यन्दृष्ट्वा राघवो नैव वृत्तमार्यमनुस्मरेत् सममार्थाय कुशलं वक्तव्यो वचनान् मम। मृदुर्नित्यं शुचिर्दक्षः प्रियो रामस्य लक्ष्मणः यथा हि वानरश्रेष्ठ दुःखक्षयकरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम राघवस्त्वत्समारम्भान् मयि यत्नपरो भवेत्। इदं ब्रूयाश्च मे नाथं शूरं रामं पुनः पुनः जीवितं धारयिष्यामि मासं दशरथात्मज। ऊर्ध्वं मासान्न जीवेयं सत्येनाहं ब्रवीमि ते। रावणेनोपरुद्धां मां निकृत्या पापकर्मणा त्रातुमर्हसि वीरत्वं पातालादिव कौशिकीम्। ततो वस्त्रगतं मुक्त्वा दिव्यं चूडामणिं शुभं प्रदेयो राघवायेति सीता हनुमते ददौ। प्रतिगृह्य ततो वीरो मणिरत्नमनुत्तमम् अङ्गुल्या योजयामास न ह्यस्य प्राभवद्भुजः। मणिरत्नं कपिवरः प्रतिगृह्याभिवाद्य च सीतां प्रदक्षिणं कृत्वा प्रणतः पार्श्वतस्थितः। हर्षेण महता युक्तः सीतादर्शनजेन सह हृदयेन गतो रामं शरीरेण तु विष्ठितः। मणिवरमुपगृह्य तं महार्हं जनकनृपात्मजया धृतं प्रभावात्। गिरिरिव पवनावधूतमुक्तः सुखितमनाः प्रतिसङ्क्रमं प्रपेदे। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 38 सर्गः। 39 सर्गः। मणिं दत्त्वा ततः सीता हनुमन्तमथाब्रवीत्। अभिज्ञानमभिज्ञातमेतद्रामाय तत्त्वतः। मणिं तु दृष्ट्वा रामो वै त्रयाणां संस्मरिष्यति
वीरो जनन्या मम च राज्ञो दशरथस्य च स भूयस्त्वं समुत्साहे चोदितो हरिसत्तम अस्मिन् कार्यसमारम्भे प्रचिन्तय यदुत्तरम् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम हनुमन्यत्नमास्थाय दुःखक्षयकरो भव तस्य चिन्तयतो यत्नो दुःखक्षयकरो भवेत् स तथेति प्रतिज्ञाय मारुतिर्भीमविक्रमः शिरसा वन्द्य वैदेहीं गमनायोपचक्रमे ज्ञात्वा सम्प्रस्थितं देवी वानरं मारुतात्मजं बाष्पगद्गदया वाचा मैथिलीवाक्यमब्रवीत् कुशलं हनुमन् ब्रूयाः सहितौ रामलक्ष्मणौ सुग्रीवं च सहामात्यं वृद्धान् सर्वांश्च वानरान् ब्रूयास्त्वं वानरश्रेष्ठ कुशलं धर्मसंहितं यथा स च महाबाहुर्मां तारयति राघवः अस्माद्दुःखाम्बुसंरोधात् त्वं समाधातुमर्हसि जीवन्तीं मां यथा रामः सम्भावयति कीर्तिमान् तत्तथा हनुमन्वाच्यं वाचा धर्ममवाप्नुहि नित्यमुत्साहयुक्ताश्च वाचः श्रुत्वा त्वयेरिताः वर्धिष्यते दाशरथेः पौरुषं मदवाप्तये मत्सन्देशयुता वाचस्त्वत्तः श्रुत्वैव राघवः पराक्रमविधिं वीरो विधिवत् संविधास्यति सीताया वचनं श्रुत्वा हनुमान् मारुतात्मजः शिरस्यञ्जलिमाधाय वाक्यमुत्तरमब्रवीत् क्षिप्रमेष्यति काकुत्स्थो हरिवृक्षप्रवरैर्वृतः यस्ते युधि विजित्यारीन् शोकं व्यपनयिष्यति न हि पश्यामि मर्त्येषु नासुरेषु सुरेषु वा यस्तस्य क्षिपतो बाणान् स्थातुमुत्सहते ग्रतः अप्यर्कमपि पर्जन्यमपि वैवस्वतं यमं स हि सोढुं रणे शक्तस्तव हेतोर्विशेषतः स हि सागरपर्यन्तां महीं शासितुमीहति त्वन्निमित्तो हि रामस्य जयो जनकनन्दिनी तस्य तद्वचनं श्रुत्वा सम्यक् सत्यं सुभाषितं जानकी बहुमेनेथ वचनं चेदमब्रवीत् ततस्तं प्रस्थितं सीता वीक्षमाणा पुनः पुनः भर्तृस्नेहान्वितं वाक्यं सौहार्दादनुमानयत् यदि वा मन्यसे वीर वसैकाहमरिन्दम कस्मिंश्चित् संवृते देशे विश्रान्तश्वो गमिष्यसि मम चेदल्पभाग्यायाः सान्निध्यात्तव वानर अस्य शोकस्य महतो मुहूर्तं मोक्षणं भवेत् गते हि हरिशार्दूल पुनरागमनाय तु प्राणानामपि सन्देहो मम स्यान्नात्र संशयः तवादर्शनजः शोको भूयो मां परितापयेत्
दुःखाद्दुःखपरामृष्टां दीपयन्निव वानर अयं च वीरसन्देहस्तिष्ठतीव ममाग्रतः सुमहांस्त्वत्सहायेषु हरिवृक्षेषु हरीश्वर कथन्नु खलु दुष्पारं तरिष्यन्ति महोदधिं तानि हरिवृक्षसैन्यानि तौ वा नरवरात्मजौ त्रयाणामेव भूतानां सागरस्यास्य लङ्घने शक्तिः स्याद्वै न ते यस्य तव वा मारुतस्य वा तदस्मिन् कार्यनिर्योगे वीरैवं दुरतिक्रमे किं पश्यसि समाधानं त्वं हि कार्यविदां वरः काममस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तः परवीरघ्न यशस्यस्ते फलोदयः बलैः समग्रैर्यदि मां रावणं जित्य संयुगे विजयी स्वपुरीं यायात् तत्तस्य सदृशं भवेत् शरैस्तु सङ्कुलां कृत्वा लङ्कां परबलार्दनः मान्नयेद्यदि काकुत्स्थः तत्तस्य सदृशं भवेत् तद्यथा तस्य विक्रान्तमनुरूपं महात्मनः भवेदाहवशूरस्य तथा त्वमुपपादय तदर्थोपहितं वाक्यं सहितं हेतुसंहितं निशम्य हनुमान् शेषं वाक्यमुत्तरमब्रवीत् देवि हरिवृक्षसैन्यानामीश्वरः प्लवतां वरः सुग्रीवः सत्त्वसम्पन्नस्तवार्थे कृतनिश्चयः स वानरसहस्राणां कोटिभिरभिसंवृतः क्षिप्रमेष्यति वैदेही राक्षसानान्निबर्हणः तस्य विक्रमसम्पन्नाः सत्त्ववन्तो महाबलाः मनःसङ्कल्पसम्पाता निदेशे हरयस्थिताः येषान्नोपरिनाधस्तान्न तिर्यक्सज्जते गतिः न च कर्मसु सीदन्ति महत्स्वमिततेजसः असकृत्तैर्महोत्साहैः ससागरधराधरा प्रदक्षिणीकृता भूमिर्वायुमार्गानुसारिभिः मद्विशिष्टाश्च तुल्याश्च सन्ति तत्र वनौकसः मत्तः प्रत्यवरः कश्चिन्नास्ति सुग्रीवसन्निधौ अहं तावदिह प्राप्तः किं पुनस्ते महाबलाः न हि प्रकृष्टाः प्रेष्यन्ते हीतरे जनाः तदलं परितापेन देवि शोको व्यपैतु ते एकोत्पातेन ते लङ्कामेष्यन्ति हरियूथपाः मम पृष्ठगतौ तौ च चन्द्रसूर्याविवोदितौ त्वत्सकाशं महासत्त्वौ नृसिंहावागमिष्यतः तौ हि वीरौ नरवरौ सहितौ रामलक्ष्मणौ आगम्य नगरीं लङ्कां सायकैर्विधमिष्यतः सगणं रावणं हत्वा राघवो रघुनन्दनः त्वामादाय वरारोहे स्वपुरं प्रति यास्यति तदाश्वसि हि भद्रन्ते भवत्वं कालकाङ्क्षिणी न चिराद्द्रक्ष्यसे रामं प्रज्वलन्तमिवानलं
निहते राक्षसेन्द्रेऽस्मिन् सपुत्रामात्यबान्धवे त्वं समेष्यसि रामेण शशाङ्केनेव रोहिणी क्षिप्रं त्वं देवि शोकस्य पारं यास्यसि मैथिले रावणं चैव रामेण निहतं द्रक्ष्यसे चिरात् एवमाश्वास्य वैदेहीं हनुमान् मारुतात्मजः गमनाय मतिं कृत्वा वैदेहीं पुनरब्रवीत् तमरिघ्नं कृतात्मानं क्षिप्रं द्रक्ष्यसि राघवं लक्ष्मणं च धनुष्पाणिं लङ्काद्वारमुपस्थितम् नखदंष्ट्रायुधान् वीरान् सिंहशार्दूलविक्रमान् वानरान् वारणेन्द्राभान् क्षिप्रं द्रक्ष्यसि सङ्गतान् शैलाम्बुदनिकाशानां लङ्कामलयसानुषु नर्दतां कपिमुख्यानामार्ये यूधान्यनेकशः स तु मर्मणि घोरेण ताडितो मन्मथेषुणा न शर्म लभते रामः सिंहार्दित इव द्विपः मारुदो देवि शोकेन मा भूत्ते मनसो प्रियं शचीवपत्या शक्रेण भर्त्रा नाथवती ह्यसि रामाद्विशिष्टः कोऽन्योऽस्ति कश्चित् सौमित्रिणा समः अग्निमारुतकल्पौ तौ भ्रातरौ तव संश्रयौ नास्मिंश्चिरं वत्स्यसि देवि देशे रक्षो गणैरध्युषितेति रौद्रे न ते चिरादागमनं प्रियस्य क्षमस्व मत्सङ्गमकालमात्रम् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 39 सर्गः 40 सर्गः श्रुत्वा तु वचनं तस्य वायुसूनोर्महात्मनः उवाचात्महितं वाक्यं सीतासुरसुतोपमा त्वां दृष्ट्वा प्रियवक्तारं सम्प्रहृष्यामि वानरः अर्धसञ्जातसस्येव वृष्टिं प्राप्य वसुन्धरा यथा तं पुरुषव्याघ्रं गात्रैः शोकाभिकर्षितैः संस्पृशेयं स कामाहं तथा कुरु दयां मयि अभिज्ञानं च रामस्य दद्याहरिगणोत्तम क्षिप्तामिषीकाङ्काकस्य कोपादेकाक्षिशातनीं मनःशिलायास्तिलको गण्डपार्श्वे निवेशितः त्वया प्रणष्टे तिलके तं किल स्मर्तुमर्हसि सवीर्यवान् कथं सीतां हृतां समनुमन्यसे वसन्तीं रक्षसां मध्ये महेन्द्रवरुणोपमः एष चूडामणिर्दिव्यो मया सुपरिरक्षितः एतं दृष्ट्वा प्रहृष्यामि व्यसने त्वामिवानघ एष निर्यातितः श्रीमान् मया ते वारिसम्भवः अतः परं न शक्ष्यामि जीवितुं शोकलालसा असह्यानि च दुःखानि वाचश्च हृदयच्छिदः राक्षसीनां सुघोराणां त्वत्कृते मर्षयाम्यहं धारयिष्यामि मासन्तो जीवितं शत्रुसूदन
मासादूर्ध्वन्न जीविष्ये त्वया हीना नृपात्मज। घोरो राक्षसराजोऽयं दृष्टिश्च न सुखामयी। त्वाञ्च श्रुत्वा विषज्जन्तं न जीवेयमहं क्षणम्। वैदेह्यावचनं श्रुत्वा करुणं साश्रुभाषितम् अथाब्रवीन्महातेजा हनुमान् मारुतात्मजः। त्वच्छोकविमुखो रामो देवि सत्येन ते शपे। रामे दुःखाभिभूते तु लक्ष्मणः परितप्यते। कथञ्चिद्भवति दृष्टा न कालः परिशोचितुम्। इमं मुहूर्तं दुःखानामन्तं द्रक्ष्यसि भामिनि। तावुभौ पुरुषव्याघ्रौ राजपुत्रावरिन्दमौ त्वद्दर्शनकृतोत्साहौ लङ्कां भस्मीकरिष्यतः। हत्वा च समरे क्रूरं रावणं सह बान्धवं। राघवौ त्वां विशालाक्षी स्वां पुरीं प्रापयिष्यतः। यत्तु रामो विजानीयादभिज्ञानमनिन्दिते प्रीतिसञ्जननं तस्य भूयस्त्वं दातुमर्हसि। साब्रवीद्दत्तमेवेति मयाभिज्ञानमुत्तमम्। एतदेव हि रामस्य दृष्ट्वा मत्केशभूषणम्। श्रद्धेयं हनुमान् वाक्यं तव वीर भविष्यति। सतं मणिवरं गृह्य श्रीमान् प्लवगसत्तमः प्रणम्य शिरसा देवीं गमनायोपचक्रमे। तमुत्पातकृतोत्साहमवेक्ष्य हरिपुङ्गवं वर्धमानं महावेगमुवाच जनकात्मजा। अश्रुपूर्णमुखी दीना बाष्पगद्गदया गिरा। हनुमन्सिंहसङ्काशौ भ्रातरौ रामलक्ष्मणौ सुग्रीवं च सहामात्यं सर्वान् ब्रूयाह्यनामयम्। यथा च स महाबाहुर्मां तारयति राघवः। अस्माद्दुःखाम्बुसंरोधात् त्वं समाधातुमर्हसि। इमं च तीव्रं मम शोकवेगं रक्षोभिरेभिः परिभर्त्सनं च। ब्रूयात्सु रामस्य गतः समीपं शिवश्च तेऽध्वास्तु हरिप्रवीर। स राजपुत्र्या प्रतिवेदितार्थः कपिः कृतार्थः परिहृष्टचेताः। अल्पावशेषं प्रसमीक्ष्य कार्यं दिशं ह्युदीचीं मनसा जगाम। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 40 सर्गः। 41 सर्गः। स च वाग्भिः प्रशस्ताभिर्गमिष्यन् पूजितस्तया। तस्माद्देशादपक्रम्य चिन्तयामास वानरः। अल्पशेषमिदं कार्यं दृष्टेयमसि ते क्षणा। त्रीनुपायानतिक्रम्य चतुर्थ इह दृश्यते। न सामरक्षस्सु गुणाय कल्पते न दानमर्थोपचितेषु युज्यते। न भेदसाध्या बलदर्पिता जनाः पराक्रमस्त्वेव ममेह रोचते। न चास्य कार्यस्य पराक्रमादृते विनिश्चयः कश्चिदिहोपपद्यते।
हतप्रवीरास्तु रणे हि राक्षसाः कथञ्चिदीयुर्यदिहाद्यमार्दवम् कार्ये कर्मणि निर्दिष्टे यो बहून्यपि साधयेत् पूर्वकार्याविरोधेन सकार्यं कर्तुमर्हति न ह्येकः साधको हेतुः स्वल्पस्यापीह कर्मणः यो ह्यर्थं बहुधा वेद स समर्थोऽर्थसाधने इहैव तावत्कृतनिश्चयो ह्यहं यदि व्रजेयं प्लवगेश्वरालयं परात्मसम्मर्दविशेषतत्त्ववित्ततः कृतं स्यान्मम भर्तृशासनम् कथन्नु खल्वद्य भवेत् सुखागतं प्रसह्य युद्धं मम राक्षसैः सह तथैव खल्वात्मबलं च सारवत् सम्मानयेन्मां च रणे दशाननः ततः समासाद्य रणे दशाननं समन्त्रिवर्गं सबलप्रयायिनं हृदि स्थितं तस्य मतं बलं च वै सुखेन मत्वाहमितः पुनर्व्रजे इदमस्य नृशंसस्य नन्दनोपममुत्तमं वनन्नेत्रमनःकान्तं नानाद्रुमलतायुतम् इदं विध्वंसयिष्यामि शुष्कं वनमिवानलः अस्मिन् भग्ने ततः कोपं करिष्यति दशाननः ततो महत्साश्वमहारथद्विपं बलं समादेक्ष्यति राक्षसाधिपः त्रिशूलकालायसपट्टसायुधं ततो महद्युद्धमिदं भविष्यति अहं तु तैः संयतिचण्डविक्रमैः समेत्य रक्षोभिरसह्य विक्रमः निहत्य तद्रावणचोदितं बलं सुखं गमिष्यामि कपीश्वरालयं ततो मारुतवत्क्रुद्धो मारुतिर्भीमविक्रमः ऊरुवेगेन महता द्रुमान् क्षेप्तुमथारभत ततस्तु हनुमान् वीरो बभञ्जप्रमदावनं मत्तद्विजसमाघुष्टं नानाद्रुमलतायुतं तद्वनं मथितैर्वृक्षैर्भिन्नैश्च सलिलाशयैः चूर्णितैः पर्वताग्रैश्च बभूवाप्रियदर्शनं नानाशकुन्तविरुतैः प्रभिन्नैः सलिलाशयैः ताम्रैः किसलयैः क्लान्तैः क्लान्तद्रुमलतायुतं न बभौ तद्वनं तत्र दावानलहतं यथा व्याकुलावरणारेजुर्विह्वला इव तालताः लतागृहैश्चित्रगृहैश्च नाशितैर्महोरगैर्व्यालमृगैश्च निर्धुतैः शिलागृहैरुन्मथितैस्तथा गृहैः प्रनष्टरूपं तदभून्महद्वनं सा विह्वला शोकलताप्रताना वनस्थली शोकलताप्रताना जाता दशास्य प्रमदावनस्य कपेर्बलाद्धिप्रमदावनस्य सतस्य कृत्वार्थपतेर्महाकपिर्महद्वलीकं मनसो महात्मनः युयुत्सुरेको बहुभिर्महाबलैः श्रियाज्वलंस्तो रणमास्थितः कपिः इत्यार्षे श्रीमद्रामायणे सुन्दरकाण्डे 41 सर्गः 42 सर्गः ततः पक्षिनिनादेन
वृक्षभङ्गस्वनेन च बभूवुस्त्राससम्भ्रान्ताः सर्वे लङ्कानिवासिनः विद्रुताश्च भयत्रस्ता विनेदुर्मृगपक्षिणः रक्षसाञ्च निमित्तानि क्रूराणि प्रतिपेदिरे ततो गतायान्निद्रायां राक्षस्यो विकृताननाः तद्वनन्ददृशुर्भग्नं तञ्च वीरं महाकपिं सता दृष्ट्वा महाबाहुर्महासत्त्वो महाबलः चकारसुमहद्रूपं राक्षसीनां भयावहम् ततस्तङ्गिरिसङ्काशमतिकायं महाबलं राक्षस्यो वानरं दृष्ट्वा पप्रच्छुर्जनकात्मजां कोऽयं कस्य कुतो वायं किन्निमित्तमिहागतः कथं त्वया सहानेन संवादः कृत इत्युत आचक्ष्वनु विशालाक्षी मा भूत्ते सुभगे भयं संवादमसितापाङ्गे त्वया किं कृतवानयम् अथाब्रवीत्तदा साध्वी सीता सर्वाङ्गसुन्दरी रक्षसां भीमरूपाणां विज्ञाने मम का गतिः यूयमेवाभिजानीत योऽयं यद्वा करिष्यति अहिरेव ह्यहेः पादान् विजानाति न संशयः अहमप्यस्य भीतास्मि नैनं जानामि कोऽन्वयं वेद्मि राक्षसमेवैनं कामरूपिणमागतम् वैदेह्या वचनं श्रुत्वा राक्षस्यो विद्रुता दिशः स्थिताः काश्चिद्गताः काश्चिद् रावणाय निवेदितुं रावणस्य समीपे तु राक्षस्यो विकृताननाः विरूपं वानरं भीममाख्यातुमुपचक्रमुः अशोकवनिकामध्ये राजन् भीमवपुः कपिः सीतया कृतसंवादस्तिष्ठत्यमितविक्रमः न च तञ्जानकी सीता हरिं हरिणलोचना अस्माभिर्बहुधा पृष्टा निवेदयितुमिच्छति वासवस्य भवेद्दूतो दूतो वैश्रवणस्य वा प्रेषितो वापि रामेण सीतान्वेषणकाङ्क्षया तेन त्वद्भुतरूपेण यत्तत्तव मनोहरं नानामृगगणाकीर्णं प्रमृष्टं प्रमदावनं न तत्र कश्चिदुद्देशो यस्तेन न विनाशितः यत्र सा जानकी सीता स तेन न विनाशितः जानकी रक्षणार्थं वा श्रमाद्वा नोपलक्ष्यते अथवा कश्रमस्तस्य सैव तेनाभिरक्षिता चारुपल्लवपुष्पाढ्यं यन्सीता स्वयमास्थिता प्रवृद्धः शिंशुपावृक्षः स च तेनाभिरक्षितः तस्योग्ररूपस्योग्रत्वं दण्डमाज्ञातुमर्हसि सीता सम्भाषिता येन तद्वनं च विनाशितं मनः परिगृहीतान्तां तव रक्षो गणेश्वर कस्सीतामभिभाषेत यो न स्यात्यक्तजीवितः राक्षसीनां वचः श्रुत्वा रावणो राक्षसेश्वरः हुताग्निरिव जज्ज्वाल कोपसंवर्तिते क्षणः तस्य क्रुद्धस्य नेत्राभ्यां प्रापतन्नास्रबिन्दवः
दीप्ताभ्यामिव दीपाभ्यां सार्चिषस्नेहबिन्दवः आत्मनः सदृशान् शूरान् किङ्करान् राक्षसान् व्याधिदेशमहातेजा निग्रहार्थं हनूमतः तेषामशीतिसाहस्रं किङ्कराणान्तरस्विनां निर्ययुर्भवनात्तस्मात् कूटमुद्गरपाणयः महोदरा महादंष्ट्रा घोररूपा महाबलाः युद्धाभिमनसः सर्वे हनुमद्ग्रहणोन्मुखाः ते कपिन्तं समासाद्य तोरणस्थमवस्थितम् अभिपेतुर्महावेगाः पतङ्गा इव पावकम् ते गदाभिर्विचित्राभिः परिघैः काञ्चनाङ्गदैः आजघ्नुर्वानरश्रेष्ठं शरैश्चादित्यसन्निभैः मुद्गरैः पट्टिशैः शूलैः प्रासतोमरशक्तिभिः परिवार्य हनूमन्तं सहसातस्थुरग्रतः हनुमानपि तेजस्वी श्रीमान् पर्वतसन्निभः क्षितावाविध्यलाङ्गूलं ननाद च महास्वनम् स भूत्वा सुमहाकायो हनुमान् मारुतात्मजः धृष्टमास्फोटयामास लङ्कां शब्देन पूरयन् तस्या स्फोटितशब्देन महता सानुनादिना पेतुर्विहङ्गा गगनादुच्चैश्चेदमघोषयत् जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहङ्कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः अर्दयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि मिषतान् सर्वरक्षसां तस्य सन्नादशब्देन ते भवन् भयशङ्किताः ददृशुश्च हनूमन्तं सन्ध्यामेघमिवोन्नतं स्वामि सन्देशनिःशङ्कास्ततस्ते राक्षसाः कपिं चित्रैः प्रहरणैर्भीमैरभिपेतुस्ततस्ततः सतैः परिवृतः शूरैः सर्वतः स महाबलः आससादाय संभीमं परिघन्तोरणाश्रितं सतं परिघमादाय जघानरजनीचरान् सपन्नगमिवादाय स्फुरन्तं विनतासुतः विचचाराम्बरे वीरः परिगृह्य च मारुतिः सहत्वा राक्षसान् वीरान् किङ्करान् मारुतात्मजः युद्धाकाङ्क्षी पुनर्वीरस्तोरणं समुपाश्रितः ततस्तस्माद्भयान्मुक्ताः कतिचित्तत्र राक्षसाः निहतान् किङ्करान् सर्वान् रावणाय न्यवेदयन् स राक्षसानां निहतं महद्बलं निशम्य राजा परिवृत्तलोचनः समादिदेशाप्रतिमं पराक्रमे प्रहस्तपुत्रं समरे सुदुर्जयम् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे
द्विचत्वारिंशः सर्गः।